वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। हरि ओम्। केन्द्रीयसंस्कृतविश्वविद्यालयस्य राजीवगान्धीपरिसरेऽस्मिन् जायमानायाः अस्याः पञ्चदिनव्यापिन्याः राष्ट्रीयकार्यशालायाः भौगोलिक आधारेण कविसमयानुशीलनम् इति विषयमधिकृत्य जायमानायाः अस्याः अन्तिमदिवसे न तु अन्तिमदिवसे अपि तु चतुर्थे दिवसे, यतोहि श्वः अन्तिमदिवसः इति शैक्षिकभ्रमणमपि अस्माभिः कल्पितमस्ति। चतुर्थे दिवसे प्रथमसत्रे भवतां समेषां स्वागतम्। अत्र विषयविशेषज्ञरूपेण भवन्तः जानन्त्येव विराजमानाः वर्तन्ते डॉक्टर सूर्य हेब्बार महाभागाः। तेषामहं पुनरेकवारं विभागपक्षतः अत्र स्वागतं व्याहरामि। सम्प्रति तान् अहमनुरुन्ध्ये यत् स्वकीय उद्बोधनेन अस्मान् अनुगृह्णन्त्विति। कवीनां मार्गः कथं, ते कथं कवितां रचितवन्तः, अथवा अस्माभिः कथं काव्यरचनं करणीयम् इति ज्ञानसमये किञ्चिदिव व्याकरणज्ञानस्य अपि आवश्यकता अस्ति। यथा वैयाकरणाः गभीररूपेण व्याकरणशास्त्रमेव स्वीकृत्य सर्वं पठन्ति, तावत्तु अधुना अस्माकम् आवश्यकं न स्यात्, परन्तु केचन प्रमुखाः विचाराः अस्माभिः ज्ञातव्याः एव। वयं सर्वेपि यानानि चालयामः। वस्तुतः याने ब्रेक् कथं कार्यं करोति, एक्सेलेटर् कथं कार्यं करोति, अथवा कुत्र क्लच इत्यस्य उपयोगः करणीयः इत्येतत् सर्वम् अवश्यं ज्ञातव्यम्। यः तद्विषये एव मेकानिक् इंजीनियरिंग वा तादृशं करोति, सः इतोपि गभीरं जानीयात्। परन्तु यानचालनार्थं यानस्य सामान्यज्ञानम् अस्माकम् आवश्यकमेव। तद्विना वयं यानं स्प्रष्टुमेव न शक्नुमः। तथैव किञ्चिदिव व्याकरणज्ञानं विना अथवा समासज्ञानं विना वयं बहु किमपि साहित्ये अपि साधयितुं न शक्नुमः। अस्माकं गाडी स्टार्ट् एव न भवति। अतः किञ्चित् वयमद्य व्याकरणे प्रविशामः। तत्र यथा व्याकरणे सूत्रं सूत्रार्थः इति पाठनं भवति, तथा पाठनं कृत्वा अहं भवतां शिरांसि न खादामि। अस्माकं कृते यद् आवश्यकं तदेव किञ्चित् सङ्ग्रहरूपेण निरूपयामि। अत्रापि बहु विचाराः सन्ति, तानपि सर्वान् अहं न वदिष्यामि। किञ्चिदिव न्यूनं कृत्वा यत्र बहु प्रसिद्धिः अस्ति, अत्यावश्यकमस्ति, तादृशानेव अंशान् उपस्थापयितुं प्रयासं करोमि। समासः इति एतत् जानन्ति एव, समसनं समासः इति प्रसिद्धं। तत्र अनेकेषां पदानाम् एकपदी भवनम् इति वक्तुं शक्यते। उदाहरणार्थं रामः, लक्ष्मणः, भरतः, शत्रुघ्नः इति कति पदानि सन्ति? 4 पदानि सन्ति। यदा समासं कुर्मः तदानीं राम, लक्ष्मण, भरत, शत्रुघ्नाः इति भवति। कति पदानि? एकं पदं भवति। एवं द्वयोः पदयोः अथवा अनेकेषां पदानाम् एकत्र स्थापनं समासः इति उच्यते। अत एव भवन्तः पुस्तकेषु पश्येयुः, यदा समस्तं पदं लिखामः तदानीं मध्ये स्थानं न भवति। इदानीम् अनेकेषां पदानाम् इत्यत्र मध्ये स्पेस् दत्तवान् अस्मि। परन्तु यदा समासः भवति राम, लक्ष्मण, भरत, शत्रुघ्नाः इति, तत्र वयं स्पेस् न दद्मः खलु। कथं लिखामः? मिलित्वा एव लिखामः, राम, लक्ष्मण, भरत, शत्रुघ्नः। यतोहि तद् एकं पदम्। तत्रापि अस्माभिः कदाचित् नो चेत् राम, लक्ष्मण, भरत, शत्रुघ्नः इति एवं पठामः इति कृत्वा पठनं सौकर्यं स्यात् इति कारणेन स्पेस् न दद्मः। कदाचित् लघुरेखां हैफन् एवं दद्मः। राम अनन्तरं हैफन्, लक्ष्मण अनन्तरं हैफन्, भरत इत्यनन्तरं हैफन् इत्येवम्। अतः यदा यदा लिखामः वयं समासस्य नियमान्
सम्यक्तया पालयित्वा एव लिखामः। कदाचित् यद्यपि गच्छति इति अस्ति, यद्यपि इति भिन्नं पदं, गच्छति इति भिन्नं पदं, यद्यपि इति लेखनीयम्, अनन्तरं दूरे गच्छति इति लेखनीयम्। एतादृशं सर्वं पालयिष्यामः, तदग्रे इतोपि ज्ञास्यामः। तर्हि किं नाम पदम्? एतत्तु व्याकरणस्य एव। सुप्तिगन्तं पदं। सुबन्ता प्रत्ययाः सन्ति, तिङन्तप्रत्ययाः सन्ति। सुबन्तस्य 21 रूपाणि भवन्ति, तिङन्तस्य प्रतिलकारं 9 रूपाणि भवन्ति सामान्यतः इत्येतावत्तु वयं जानीमः, अतः अधिकं मास्तु। समासः केषां भवति? प्रायेण सुबन्तानाम् एव समासः भवति इति। अनेकेषां पदानाम् एकपदी भवनं समासः इति उक्तं। तर्हि भवन्तः पुनः प्रश्नं पृच्छेयुः, गच्छति इति एकं पदं, क्रीडति इति एकं पदम्, एतयोः पदयोः समासः भवतु इति चेत् नास्ति। प्रायेण सुबन्तानामेव भवति। कदाचित् तिङन्तानामपि खादता मोदता इति अस्ति, तत् त्यजतु इदानीं, तद् अत्यल्पस्थानं। काव्येषु अपि बहूनि उदाहरणानि न लभ्यन्ते, अतः प्रायेण सुबन्तानाम् एव समासः इति विषयं स्वीकृत्य वयम् अग्रे गच्छामः। एते सुप्रत्ययाः भवन्तः जानन्ति, अतः अग्रे गच्छामि। सुप्रत्ययाः प्रातिपदिकानां भवन्ति। प्रातिपदिकाः नाम के? अर्थवद धातुरप्रत्ययः प्रातिपदिकम् इति सर्वमस्ति। सामान्यम् अस्माकं भाषया वदामः चेत् नामपदानि सर्वाणि अपि प्रातिपदिकानि। राम, लक्ष्मण, सीता इत्यादिकं, चषकः, चषक इति तत् प्रातिपदिकं, प्रातिपदिकानां भवति इति सुप्रत्ययाः। एवं कृत्तद्धितसमासाश्च इति। धातूनां यदा कृत् प्रत्ययाः भवन्ति, उदाहरणार्थं कृत् प्रत्ययस्य एकः धातुः अस्ति कृ इति, तस्य एकः कृत् प्रत्ययः क्ता प्रत्ययः भवति। कृ क्ता प्रत्ययः रूपं किं भवति? कृता इति भवति। गम् इति धातुः अस्ति, क्तवतु इति प्रत्ययः अस्ति, रूपं किं भवति? गतवान् अथवा गतवती इति रूपं भवति। एवमेव पठ् इति धातुः अस्ति, शत्रु इति प्रत्ययः भवति, रूपं किं? पठन् अथवा पठन्ति। अनन्तरं वन्द इति धातुः अस्ति, शानच् प्रत्ययः भवति, रूपं किं? वन्द शानच्। शानच् प्रत्ययः शत्रुप्रत्यय अर्थे एव आत्मनेपदी धातूनां भवति। तर्हि वन्द शानच् वन्दमानः खलु, वन्दते वन्दमानः। तर्हि वर्धते, स्पर्धते, कंपते, लज्जते, सहते इत्येवं भवति। कुत्रचित् रूपभेदः अस्ति, यथा भुङ्क्ते भुञ्जानः इत्यादिकं, परन्तु शानच् प्रत्ययः सर्वत्र भवति। इदानीं भुञ्जान इति रूपं लभ्यते, गतवत् इति रूपं लभ्यते, पठत् इति रूपं लभ्यते, तत्सर्वमपि प्रातिपदिकम् इति वयं वदामः। एवं प्रातिपदिकानन्तरं प्रत्ययः भवति, तदानीं नामपदम् इति वदामः। नामपदं भवति, तद्भवतु। इदानीं समासस्य एतस्य च बहु सम्बन्धः तत्र नास्ति। यथा उदाहरणं रामः इति कृत् प्रत्ययस्य उदाहरणमपि तत्र दर्शितमस्ति। एवं यत्किमपि कृत् प्रत्ययान्तं पदमस्ति चेत् एवं 9 विभक्तिषु रूपाणि भवन्ति, अव्ययानि विहाय। यथा रामः, रामौ, रामाः इति अस्ति। एवं कृतवान् इति अस्ति, तद्वस्तुतः क्रियापदम् इव भासते, परन्तु क्रियापदं नास्ति। तस्य 9 रूपाणि भवन्ति। कानि 9 रूपाणि? एकवारं वदामः। कृतवान्, कृतवन्तौ, कृतवन्तः। एतदेव स्त्रीलिङ्गे वदामः चेत् कृतवती, कृतवत्यौ, कृतवत्यः। कृतवतीं, कृतवतीः। अग्रे कृतवत्या, कृतवत्याः, कृतवतीभ्यां, भवतु कृतवतीषु इति किमपि ये जानन्ति ते उक्तवन्तः।
अन्ये मुखचालनं कृतवन्तः, अन्ये इतोपि केचन मौनेन आसन्। भवतु आहत्य एवं सन्ति इति सामान्यज्ञानं तु सर्वेषाम् अस्ति। तर्हि अनेकेषां सुबन्तानां मध्ये समासः भवति। यथा सीतायाः इति एकं पदं, पतिः इति एकं पदं, समस्तं पदं किम् अभवत्? सीतापतिः। पीतम् अम्बरं यस्य सः, पीतम् इति एकं पदम्, अम्बरम् इति एकं पदं, किम् अभवत्? रामश्च लक्ष्मणश्च गृहस्य समीपम् उपग्रहम् इति। सुबन्ततिङन्तयोः समासः प्रायेण न भवति। यदा रामः गच्छति समासः भवति वा? न भवति। वृक्षः अपतत् समासः भवति वा? किमर्थं न भवति? एकः सुबन्तः अस्ति, एकः तिङन्तः अस्ति। भवान् गच्छतु समासः भवति वा? बालकः किमस्ति? हसति, समासः नास्ति। भवती खादेत्, पुनः समस्तपदं किमपि नास्ति तत्र। किमर्थम्? एकः सुबन्तः अस्ति, एकः तिङन्तः अस्ति। अत्र तिङन्तानां मध्ये अपि समासः प्रायेण न भवति। यथा पठति हसति, गच्छति गच्छेत्, आगच्छति आगच्छेत्, हसति पठति इति, अथवा हसति अपतत् इति एवं किमपि अस्ति चेत् तत्रापि समासः न भवति। कुत्रचित् खादता मोदता इति दीर्घं भवेत्, तद् ह्रस्वः अस्ति इति मन्ये। दीर्घः अस्ति वा? ह्रस्वः अस्ति, दीर्घः भवेत्। खादता मोदता इति इत्यादिषु क्वचित् भवति। तस्य विषये अस्माकम् इदानीं मास्तु, वयं पूर्वं यत् सरलम् अस्ति तत् पठामः। सुबन्तानां मध्ये अपि समासः सर्वदा न भवति। तर्हि यत्किमपि सुबन्तद्वयं स्वीकरोतु, समासं करोतु, मम इच्छा इति वदामः चेत् तद् न भवति। यथा बालकः गतवान्, अन्नं भुक्तम्, अन्नं भुक्तम् इत्यत्र समासः न भवति। देवालयं गन्तुम् इत्यत्र समासः न भवति। अन्यत् किमस्ति? वानराय दत्तवान्, वानर दत्तवान् इति समासः न भवति। एवम् अस्माकम् इच्छया समासं कर्तुं वयं न शक्नुमः इति। द्वयोः सुबन्तयोर्मध्ये एव समासः सामान्यतः भवति इति। अधः अस्ति द्वन्द्वसमासे अनेकेषामपि भवति इति। यथा सीतापतिराज्यम् इति अस्ति। तदानीं समासः कथं करणीयः अस्माभिः? सीतायाः पतिः सीतापतिः, सीतापतेः राज्यं सीतापतिराज्यम् इति एकैकशः अस्माभिः समासः करणीयः, समासः वक्तव्यः। एतद् अस्माकं स्तरे अस्मान् कोऽपि समासः कः इति पृच्छति चेत् एवं। परन्तु इदानीं प्रौढशाला पाठ्यपुस्तकेषु यदि सीतापतिराज्यम् इति भवति, तदानीं कथम् उत्तरं लेखनीयं भवति भवद्भिः? सीतापतेः राज्यं सीतापतिराज्यं तावद् उत्तरलेखनेन पर्याप्तं भवति। तत्र अङ्कान् यच्छन्ति। अन्तिमसमासः कः अस्ति इत्येव ते पश्यन्ति। मध्ये शतसमासाः भवेयुः, तेषां चिन्ता नास्ति। अतः वयम् अस्मान् कोऽपि सीतापतिराज्यम् इत्यस्य समासं वदतु इति उक्तवान् चेत् कथं वदामः? सीतायाः पतिः सीतापतिः इति वयं वदामः इति। द्वन्द्वसमासे तु अनेकेषामपि पदानां युगपत् समासः शक्यते। यथा रामश्च लक्ष्मणश्च भरतश्च शत्रुघ्नश्च, राम लक्ष्मण भरत शत्रुघ्नाः इति। पश्यतु, समस्तं पदं सीतापतिः इति, विग्रहवाक्यं सीतायाः पतिः इति। विग्रहेपि द्विविधमस्ति। एतत् सर्वं साहित्यिकानाम् अस्माकं परिचयः भवेत् तावदेव। बहु एतद्विषये चिन्तनीयं नास्ति। स्वपदविग्रहः अस्वपदविग्रहः इति। स्वपदविग्रहे यदा समस्तं पदं भवति तदनन्तरमपि विग्रहवाक्ये यत् पदद्वयम् अस्ति तद्द्वयमपि श्रूयते। उदाहरणार्थं किमस्ति तत्र? उत्तमः बालकः, उत्तम इति पदमपि अस्ति, बालक इति पदमपि अस्ति। यदा समासः अभवत् तदा उत्तम बालकः इति। अश्वपदविग्रहे कृष्णस्य समीपम् उपकृष्णम् इति अस्ति। अश्वपदविग्रहे सामान्यतः एकं पदं न श्रूयते। इदानीं समीपम् इति पदं न श्रूयते अत्र। कृष्णस्य समीपं समस्तपदं किम् अभवत्? उपकृष्णम् इति। एतत् केवलं परिचयार्थं दत्तं, बहु एतस्य विषये चिन्तनीयं नास्ति। पूर्वपदम् उत्तरपदम् इति भवति। विग्रहवाक्ये यद् पूर्वं भवति तत् पूर्वपदं, यद् उत्तरे भवति तद् उत्तरपदं। यथा देवस्य आलयः देवालयः इति समासः।
अत्र पूर्वपदं किं देवस्य, उत्तरपदम् एतस्य विषये पुनः पुनः अन्यानि उदाहरणानि दत्वा वक्तव्यमस्ति वा? एकं वदामि, भवन्तः वदन्तु। सीतायाः पतिः, पूर्वपदं किम्? उत्तरपदं पतिः इति। नीलः कंठे यस्य सः, पूर्वपदम् उत्तरपदं कंठे इति। एवं हरिश्च हरश्च, पूर्वपदम् उत्तरपदं। बहु सरलमस्ति, अतः न पृच्छामि, अग्रे कठिनान् प्रश्नान् पृच्छामि। अस्तु, समासभेदाः कथम् इत्युक्ते पूर्वोत्तरपदयोः प्रधानता इति विषयम् अवलम्ब्य समासस्य चत्वारः भेदाः मुख्याः। पूर्वोत्तरपदयोः प्राधान्यं कस्य इति आश्रित्य प्रायेण उत्तरपदार्थप्रधानः तत्पुरुषः। सर्वत्र प्रायेण इति अस्ति, तत् किमर्थं? कुत्रचित् एतस्य किं लक्षणं न सम्भवति इत्यपि भवितुम् अर्हति, परन्तु अनेकस्थलेषु अस्माकं साहित्यिकानां एतावत् पर्याप्तम्। इतोपि सूक्ष्मचिन्तनं वैयाकरणाः कुर्वन्ति। प्रायेण उत्तरपदार्थप्रधानः, तत् कथम् उत्तरपदार्थप्रधानम् इति ज्ञायते? एकं क्रियापदं योजनीयम्। वनं गच्छति इति योजयामः। दशरथपुत्रः वनं गच्छति। दशरथपुत्रः इत्यस्य विग्रहः कथं? दशरथस्य पुत्रः दशरथपुत्रः। इदानीं दशरथ इति पूर्वपदम्, उत्तरपदं किम्? पुत्रः इति उत्तरपदम्। एवं दशरथस्य पुत्रः इति अस्ति। तत्र तर्हि दशरथस्य पुत्रः इत्यत्र वनं गच्छति इति योजयामः चेत् दशरथः वनं गच्छति वा पुत्रः वनं गच्छति वा? कस्यापि सन्देहः नास्ति खलु? दशरथपुत्रः वनं गच्छति, अतः तत्पुरुषः समासः, उत्तरपदार्थप्रधानः तत्पुरुषः। एवम् अन्यद् उदाहरणमपि वक्तुं शक्नुमः। सीतापतिः रावणं मारितवान् इति अस्ति। तत्र सीता रावणं मारितवती वा पतिः रावणं मारितवान् वा? पतिः। अतः पतिः इति प्रधानम्, अतः उत्तरपदार्थप्रधानः तत्पुरुषः इति। एवं प्रायेण उभयपदार्थप्रधानः द्वन्द्वः, द्वितीयं त्यजामः, अनन्तरम् आगच्छामः, तत्र तृतीयं पश्यामः। उभयपदार्थप्रधानः द्वन्द्वः हरिहरौ इति अस्ति। हरिहरौ वनं गच्छतः इति वदामि। एतद्वाक्यं यदा वदामि, हरिः वनं गच्छति वा हरः वनं गच्छति? द्वयोः न, द्वौ अपि गच्छतः। एवं सीतागीते क्रीडतः इति अस्ति। सीता क्रीडति उत गीता क्रीडति? द्वेपि। अतः पूर्वपदम् अपि प्रधानम्, उत्तरपदम् अपि प्रधानम्। उभयपदार्थप्रधानः द्वन्द्वः इति। प्रायेण अन्यपदार्थप्रधानः बहुव्रीहिः इति एकं लक्षणम्। अन्यथा यस्य सः येन सः इत्यादिकं यत्र भवति तत् बहुव्रीहिः। अन्यपदार्थप्रधानः कथम्? इदानीं त्रिनेत्रः इति अस्ति। त्रिनेत्रः इति त्रिनेत्रः किं करोति? खादति इति स्वीकुर्मः। त्रिनेत्रः खादति। त्रिनेत्रः इत्यत्र त्रीणि इति एकं पदं, नेत्र इति एकं पदं। त्रीणि इति संख्या खादति वा न खादति? नेत्रं खादति वा न खादति? तर्हि कः खादति? त्रिनेत्रः इत्युक्ते कः? यस्य सः, कस्य? शिवस्य। अतः शिवः खादति। शिवः इति त्रि इत्यस्य अर्थः अपि शिवः न, नेत्र इत्यस्यापि अर्थः शिवः न, परन्तु त्रिनेत्र शब्दस्य शिव इति अर्थः। अतः अन्यपदार्थप्रधानः कः? बहुव्रीहिः इति।
प्रायेण पूर्वपदार्थप्रधानः अव्ययीभावः इति अस्ति लक्षणे। तत्र पूर्वपदार्थप्रधानता कथम् इति किञ्चित् क्लेशः अस्ति। उपवृक्षम् इत्यस्य वृक्षस्य समीपम् इति पदच्छेदः। इदानीम् उपवृक्षम् उपविशति इति अस्ति चेत् वृक्षस्य समीपे इति आगच्छति। समीपे इति उत्तरपदमस्ति, परन्तु वृक्षः प्रधानः, वृक्षः तत्र भवेदेव। अत्र तत्पुरुषे द्वन्द्वे कर्मधारये च यथा वयम् अतिस्पष्टतया ज्ञातवन्तः तथा अव्ययीभावे न ज्ञायते। चिन्ता नास्ति, तद् न आवश्यकम् अस्माकं। वयम् अग्रे गच्छामः। एतदेव उक्तवान् अत्र। पश्यतु, इदानीं भेदाः, वयं भेदगणने तत्पराः न, तथापि एवं पश्यामः चेत् तत्पुरुषे एतावन्तः भेदाः, बहुव्रीहौ एतावन्तः, द्वन्द्वे एतावन्तः, अव्ययीभावे एतावन्तः भेदाः भवन्ति। भवन्तु नाम तद् अस्माकं मास्तु, साहित्यिकानाम्। आवश्यकं चेत् अनन्तरं पश्यतु। तत्पुरुषः सामान्यः, प्रथमा तत्पुरुषः, द्वितीया तत्पुरुषः इति बहु अस्ति। तत्सर्वं ससूत्रं वस्तुतः अस्माभिः पठनीयं, परन्तु इदानीं मास्तु। अतः यद् प्रमुखं तदेव पठन्तः गच्छामः। यथा अर्धं ग्रामस्य अर्धग्रामः इति प्रथमा तत्पुरुषः। एकवारं पठामः केवलं। ग्राङ्गतः पठतु। द्वितीया तत्पुरुषः नखैः भिन्नः। एतद् भवतु। सर्वविध तत्पुरुषाः भवन्ति काव्येषु, तत्र तत्र उदाहरणानि अपि लभ्यन्ते। परन्तु अस्माभिः अतिमुख्यरूपेण द्रष्टव्याः तत्पुरुषाः के इत्युक्ते मुख्यरूपेण द्वौ। एकः तृतीया तत्पुरुषः, एकः षष्ठी तत्पुरुषः। तत् पश्यामः। एतद् किञ्चित् पठनीयम् अस्माभिः। तत्पूर्वं किं समासे विशेषनियमाः इति। विभक्तिप्रत्ययस्य लोपः करणीयः, तदनन्तरं समासान्ते विभक्तिप्रत्ययस्य योजनं करणीयम्। उदाहरणार्थं देवस्य आलयः इति अस्ति। अत्र देवस्य इत्यत्रापि विभक्तिप्रत्ययः अस्ति, आलयः इत्यत्रापि विभक्तिप्रत्ययः अस्ति। वयमिदानीं नूतनं पदं स्रष्टुम् इच्छामः। अतः द्वयोः अपि विभक्तिप्रत्ययस्य नाशः करणीयः इति। उदाहरणार्थं चिन्तयतु। वस्तुद्वयम् अस्ति, तयोः योजनं करणीयं चेत् तत्र अनपेक्षितभागः यः अस्ति तद् कर्तनीयं। तथैव समासेऽपि विभक्तिः अनपेक्षितभागः, तत् कर्तयामः। विभक्तिं कर्तयामः चेत् देव आलय इत्येव तिष्ठति। तत्र पश्यतु, देव आलय इति अस्ति। अनन्तरं सन्धिः करणीयः, विभक्तिः समग्रपदस्य योजनीया। अतः देवालयः इति रूपं भवति। एतत् पर्याप्तम् एतावत्। पश्यतु, विग्रहकरणे स्वातन्त्र्यं वर्तते। वक्तुः अभिप्रायमाश्रित्य विग्रहः करणीयः। एतद् कथम् इति अग्रे अहं स्पष्टं वदामि। विग्रहानन्तरं तु प्रातिपदिकमात्रम् अवशेषणीयं। तदनन्तरं सन्धिकार्यादिकम् अस्ति चेत् अवश्यं करणीयम्। समस्तपदस्य अन्ते पुनः अपि विभक्तिः योजनीया, पुनः अपेक्षिता विभक्तिः योजनीया। वाक्ये अविद्यमानं पदं चेत् प्रथमा विभक्तिः योजनीया। इदानीम् उदाहरणार्थं देवालयस्य इति अस्ति, तदानीं देवस्य आलयः देवालयः, तस्य देवालयस्य इति करणीयं। केवलं किमपि नास्ति, देवालयः इति अस्ति चेत् देवालयः इत्येव स्थापनीयम् इति आशयः। यत्र प्रातिपदिकस्य अन्ते नकारः अस्ति तस्य लोपः भवति, तद् वयम् अग्रे पश्यामः। इदानीम् अत्र षष्ठीविभक्तेः उदाहरणानि सन्ति। एतस्य विग्रहवाक्यानि भवद्भिः वक्तव्यानि। सीतापतिः विग्रहवाक्यं कथम्? अग्रे आम्रस्य रसायनम्।
हा प्रजानां पश्यतु पूर्वं सर्वं भवन्तः एकवचने कृतवन्तः सीतायाः पतिः राधायाः पतिः आम्रस्य रसायनम् इति सर्वं परन्तु प्रजानाम् इति किमर्थं बहुवचने कृतवन्तः अर्थं मनसि निधाय भवन्तः साहित्यिकाः इति एतेन ज्ञायते अर्थं मनसि निधाय बहुवचनं कृतवन्तः छात्रसङ्ख्या इत्यस्य हा छात्राणां संख्या इति यदि छात्रसङ्ख्या छात्रस्य संख्या इति अपि वयं कर्तुं शक्नुमः व्याकरणदृष्ट्या दोषः नास्ति परन्तु छात्रसङ्ख्या इत्यस्य अर्थः छात्रस्य दूरवाणीसङ्ख्या इति भवितुमर्हति छात्राणां संख्या इति बहुवचनं कुर्मः चेत् छात्राणां संख्या यद्यपि 80 अस्ति तथापि अत्र 20 अस्ति इति एवं वयं ज्ञातुं शक्नुमः खलु अग्रे रन्ध्रः गोः पुच्छम् एतत् कथम् अधिकारी अग्रे उत्तमं शक्तिमतः सामर्थ्यं मनसः रोगः राजस्य न राज्ञः गृहं तत्र पश्यतु मनोरोगः शिरोवेदना इति अस्ति मनोरोगः शिरोवेदना इति अस्ति शिरो इति जातमस्ति परन्तु हस्तस्य वेदना इति चेत् हस्तवेदना तथा किमर्थम् सकारान्त नपुंसकलिंग पदे एतद् अस्माभिः अवगन्तव्यं किं भवति मनो इति ओकारः भवति पूर्वमपि अहम् उक्तवान् वा अत्र न खलु एवं नासिकायाः रन्ध्र इत्यादिषु चिन्ता एव नास्ति एवं अत्र विद्यमानं सर्वमपि कस्य समासस्य उदाहरणं षष्ठी तत्पुरुष समासस्य उदाहरणम् इति षष्ठी तत्पुरुष समासः अत्यन्तं प्रधानः सूत्रं विनापि वयं कर्तुं एकं सूत्रम् अस्ति तद् सर्वत्र अन्वेति परन्तु प्रथमा द्वितीया तथा सर्वं कर्तुं न शक्यते यत्र कुत्रापि कथं रामस्य गृहं रामगृहम् इति कर्तुं शक्नुमः परन्तु रामम् आह्वयति इत्यत्र रामाह्वयति इति कर्तुं न शक्नुमः ज्ञातम् अस्तु अन्यदेकमस्ति तृतीया तत्पुरुषम् तृतीया तत्पुरुष समासः तृतीया तत्पुरुषः सः अपि किञ्चित् प्रसिद्धः अस्माभिः ज्ञातव्यः क्ता प्रत्ययस्य पदानि सन्ति यथा पठति पठितं लिखति खादति नयति पृच्छति पश्यति आह्वयति गच्छति खादति क्रीडति हसति वदति उक्तम् इति वक्तुं शक्यते वस्तुतः उदितम् इति भवति वक्ति इत्यस्य उक्तम् इति भवति भवतु चिन्ता अस्ति अर्थः समानः स्थापयति स्थापितम् इच्छति इष्टं पचति पक्तं न पक्वं पक्वम् इति एवं क्ता प्रत्ययान्त पदानि यानि भवन्ति तेन सह तृतीया तत्पुरुषः भवति कीटेन खादितं कीटेन खादितं कीटखादितम् इति कालिदासेन रचितं कालिदास रचितं व्यासेन विरचितं पित्रा कृतं पितृकृतं मात्रा दत्तम् एवं तृतीया तत्पुरुषः भवति तृतीया तत्पुरुषः भवति षष्ठी तत्पुरुषः भवति इदानीं वयं तृतीया तत्पुरुषस्य 5 उदाहरणानि षष्ठी तत्पुरुषस्य 5 उदाहरणानि विग्रहसहितं लेखितुं प्रयासं कुर्मः शीघ्रं भवेत् अहम् अधिकसमयम् अद्य न ददामि 5 उदाहरणानि निमेषद्वयं ददामि एकैकस्य कृते 1 निमेषः
मानवौ हा? नास्ति वा? एक एव मानवः। कस्य मानवस्य श्वः आगच्छति वा तत्र? तेषां नास्ति। सोमप्रकाशः अपि नागतवान्। सोमप्रकाशः कोऽपि आसीत्। लिखितवन्तः वा? वयं बहु सरलं विषयं पाठयन् अस्ति इति चिन्तयामः, परन्तु उदाहरणं लिखतु इति वदामः चेत् न लिखामः। पठति वा मनस्विनी? पठतु यावत् लिखितवती तावत्। न लिखितवती एकमपि। पठतु। तृतीय तत्पुरुषस्य श्यामेण पीतं श्यामपीतं राधया दृष्टं राधा दृष्टं ऋषिणा उदितं ऋष्युक्तं जलेन भरितं जलभरितं रामेण दत्तं रामदत्तं। षष्ठी तत्पुरुष शारदायाः भवनं शारदा भवनं हंसानां समूहः हंससमूहः राज्ञः माता राजमाता गुरोः पादुका गुरुपादुका कृष्णस्य वस्त्रं कृष्णवस्त्रम्। किं रचना? समासः न तद्धितः तद् दशरथी दशरथस्य पत्नी प्रत्ययः भवतु। इदानीम् अहं किम् उक्तवान्? समासं लिखतु इति उक्तवान्, भवती तद्धितं लिखितवती। भवती तद् समासे किं भवति वदतु? दशरथस्य पुत्रः वदतु वदतु शङ्करभाष्यं कथं? शाङ्करं न शङ्करस्य शङ्करभाष्यम्। ओष्ठयोः रागः बहु उत्तमम्। ओष्ठरागः किं सुष्मिता वदति वा? एषा साई लक्ष्मी साई श्रीलक्ष्मी श्रेया। लतायाः अग्रभागः लताग्रभागः रामस्य राज्यं रामराज्यम् अधिकारिणः क्षेत्रः अधिकारी क्षेत्रः क्षेत्रम्
अधिकारिणः क्षेत्रम् अधिकारी क्षेत्रम् हा राज्ञः पुरुषः राजपुरुषः हा। राज्यस्य पालः राज्यपालः हा पालः भवतु भवति सत्यं यावत् लिखितवती तावत् पठतु चिन्ता नास्ति तृतीयायाः अनन्तरं पश्यामः षष्ठी पठतु पार्वती प्रियः पार्वत्याः प्रियः हा। उदरवेदना उदरस्य वेदना हा दशरथपुत्रः दशरथस्य पुत्रः हा अस्तु पश्यतु वयं न स्मरामः एवं वदति चेत् झटिति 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 पदानि स्मरेयुः भवन्तः अत्र पुरतः पश्यति चेदेव ज्ञायते ओ किमिति सीतायाः पतिः सीतापतिः एकं ज्ञायते चेत् रामायणे बहूनि पात्राणि सन्ति दशरथस्य पुत्रः दशरथपुत्रः कौसल्यायाः पुत्रः कौसल्यापुत्रः भरतस्य अग्रजः भरताग्रजः अन्यत् स्वीकुर्वन्तु कान्तिः इति पदं स्वीकुर्वन्तु दन्तानां कान्तिः दन्तकान्तिः हस्तस्य कान्तिः हस्तकान्तिः नगरस्य कान्तिः नगरकान्तिः प्राणिनः किमपि नाम स्वीकरोतु कपेः चेष्टा कपिचेष्टा उरगस्य चेष्टा उरगचेष्टा पश्यतु कथं सरलम् अस्ति कति अपि लेखितुं शक्यते वदति वा राज्ञः पुरुषः राजपुरुषः एतद् सिद्धान्तकौमुद्याम् एव अस्ति तद् मास्तु अन्यत् प्रजानां पतिः प्रजापतिः हा देवस्य आलयं देवालयम् आलयः देवस्य आलयः देवालयः वानराणां चेष्टा वानरचेष्टा जलेन पूरितं जलपूरितम् भवतु सम्यक् इदानीं कर्मधारयं पश्यामः तत्पुरुषे अन्यभेदाः सन्ति ते अपि अस्माभिः ज्ञातव्याः श्रीजा वक्तुम् इच्छति वा वदतु षष्ठी तत्पुरुष मातृशाटिका मातुः शाटिका यशोदा पुत्रः यशोदायाः पुत्रः राजाज्ञा राज्ञः आज्ञा पशुसंख्या पशूनां संख्या अस्तु एवं पश्यतु इदानीं कर्मधारयः इति अस्ति कर्मधारय समासे यद्यपि बहवः भेदाः सन्ति नवभेदाः सन्ति तत्रापि अस्माकं द्वित्रभेदाः बहु प्रधानाः तद्वदामि आदौ एतत् पठामः नीलः मेघः नीलमेघः विशेषणपूर्वपदः पठामः नीलः मेघः वैयाकरणः खसूचिः वैयाकरणखसूचिः विशेषणोत्तरपदः अहं पाठयामि अनुवदन्तु वैयाकरणः खसूचिः वैयाकरणखसूचिः विशेषणोत्तरपदः शीतम् उष्णं शीतोष्णं विशेषणोभयपदः मेघः इव श्यामः मेघश्यामः उपमानपूर्वपदः नरः व्याघ्रः इव नरव्याघ्रः उपमानोत्तरपदः विद्या एव धनं विद्याधनम् अवधारणपूर्वपदः आम्र इति वृक्षः आम्रवृक्षः संभावनापूर्वपदः शाकप्रियः पार्थिवः शाकपार्थिवः मध्यमपदलोपः अन्यो देशः देशान्तरं मयूरव्यंसकः अन्यत् सर्वं त्यजामः प्रथमम् अस्ति नीलः मेघः नीलमेघः इति नीलः इति विशेषणं मेघः इति विशेष्यम् अतः यदा समासं कुर्मः तदानीं किं भवति नीलमेघः इति भवति एवमेव उत्तमः बालकः उन्नतः वृक्षः एवं विशालः प्रदेशः दीर्घः दण्डः एतादृशं सर्वमपि विशेषणपूर्वपदसमासः भवति अत्र एकः अंशः अवधातव्यः यदा स्त्रीलिङ्गे वदामः तदानीं पुंवद्भावः भवति उत्तमा बालिका उत्तमम् एवम्
उन्नता बालिका, सुन्दरी बालिका, तद् शीघ्रम् उक्तवान् सः, सुन्दरी इति दीर्घः अस्ति, तथापि पुंवद्भावः सुन्दरबालिका इत्येव भवति, सुन्दरी बालिका इति न भवति। एवं नूतना शाटिका, एवं स्त्रीलिङ्गे पुंवद्भावः भवति, पुंलिङ्गे तथैव भवति इति। तर्हि भवन्तः उदाहरणानि वक्तुं शक्नुवन्ति वा? लेखनं मास्तु, वदन्तु। पूर्वं विशेषणं भवेत्, विशेषणानि बहूनि सन्ति, उत्तम, उन्नत, श्रेष्ठ, कनिष्ठ, गरिष्ठ, वरिष्ठ, कति आवश्यकानि? बहु उत्तमम्, उत्तमं। कः समासः अत्र? विशेषणपूर्वपदः कर्मधारय। सामान्यतः विशेषणपूर्वपदः इति त्यजामः वयं, कर्मधारय समासः इति वदामः। अस्तु, भवतु। अनन्तरं स्वर्णमयं कङ्कणं, स्वर्णमय कङ्कणं, श्रेष्ठः सुरनाम। एतस्य यदा वयं विग्रहं कथयामः, नीलश्चासौ मेघश्च इति कथनक्रमः अपि अस्ति, एवमपि वयं कथयितुं शक्नुमः, असौ इति योजयित्वा। श्रेष्ठः पुरुषः, श्रेष्ठपुरुषः, श्रेष्ठपुरुषः इत्येवं समासः भवति। एषः कर्मधारयः विशेषणपूर्वपदः। इदानीं भवन्तः, वयं साहित्यिकाः अधिकतया उपयोगं कुर्मः, चतुर्थं मेघः इव श्यामः, मेघश्यामः इति। एवं मेघश्यामः इति भवति। तत्र किं किम् अस्ति? मेघ इव श्यामः, उपमेयम् उक्तं नास्ति, किमपि उपमानम् उक्तमस्ति, पूर्वपदे अस्ति तद् मेघः इति। अनन्तरं साधारणधर्मः अस्ति, तत्र उपमानपूर्वपदः समासः, मेघ इव श्यामः, मेघश्यामः इति। तादृशं वयं बहु वक्तुं शक्नुमः। चन्द्र इव धवलः, चन्द्रिका इव धवलम् इति। माहिषञ्च शरच्चन्द्र चन्द्रिका धवलं दधि, एतत् जानन्ति वा? अस्तु, तदनन्तरं वदिष्यामि अग्रिमकक्षायाम् एतस्य विषये। भवतु। एवं वयं किं वक्तुं शक्नुमः एतस्य उदाहरणानि? तद् सूर्यतेजाः इति, यस्य सः इति सर्वं योजनीयं भवति। वज्रमिव कठोरं, वज्रकठोरं, बहु उत्तमम्। कुसुमम् इव कोमलं, तत् किम्? तद् प्रथमस्य उदाहरणं, कृष्णः सर्पः, कृष्णसर्पः इति। एवम् एतद् भवति। अनन्तरम् अत्यन्तप्रसिद्धं सप्तमम्, आम्र इति वृक्षः, आम्रवृक्षः इति। भारतम् इति देशः, शृङ्गेरी इति परिसरः, एषः अपि कर्मधारयः। एतादृशं बहु वक्तुं शक्नुवन्ति। रचना इति बालिका, रचना बालिका इति भवति एतादृशसमासः अपि। वयम् एतद् वक्तुं शक्नुमः। वदन्तु, एतद् बहु सरलम् अस्ति। राज्यं देशः इति स्वीकुर्वन्ति चेत् पर्याप्तम्। आम्रम् इति फलम्, आम्रफलम्, उत्तमम्। उत्तमम्। पीतम् अम्बरं, पीताम्बरं, तत् किं? प्रथमं पीतम् इति अम्बरं न, विशेषणपूर्वपदं। यदा एवं वदामः बहु कन्फ्यूस् भवति अस्माकं। पीतम् इव अम्बरं न, पीतं च तद् अम्बरं च पीताम्बरम् इति। राज्यम्, उत्तमम्। वदतु पुनः। बहु उत्तमं। हिमालय इति पर्वतः, हिमालयपर्वतः। एवं रेवा इति नदी, रेवा नदी, उत्तमं। पश्यतु, एवं तत्पुरुषे
अस्माभिः तृतीया तत्पुरुषः दृष्टः, अनन्तरं षष्ठी तत्पुरुषः दृष्टः, कर्मधारयस्य त्रीन् भेदान् विस्तरेण दृष्टवन्तः। एतत् पर्याप्तम्। अत्र स्मरणीयं महच्छब्दस्य अकारान्तता भाषितपुंस्त्वम् इति। महच्छब्दस्य अकारान्तता इत्युक्ते महत् नगरं महानगरं, महत् नगरं महदनगरं किमपि न भवति। महान् पुरुषः महापुरुषः, महती नदी इति भवति इति ज्ञातव्यं। पश्यतु एतत् सर्वं अत्र भवन्तः वदन्तु, पश्यामः। तदेव कथम् उत्तमः दाडिमं फलं न, दाडिमम् इति फलम् उत्तमं। न्यूनञ्च अधिकञ्च तद् अस्माभिः न उक्तं। गोधनम्, अत्रापि अस्माभिः चिन्तनं न कृतं। गौः एव धनं गोधनम् इति वक्तुम् एवकारे विद्याधनम् इति सर्वमस्ति खलु, तथा भूमाता इत्यत्रापि तथैव। भूः एव माता भूमाता। महागृहं महावेगः महद्वेगः, महान् वेगः महावेगः। एतस्य केऽपि जानन्ति वा किमस्ति तद्? कलान्तरम् इति अस्ति। तत् कथं तस्य विग्रहः केऽपि जानन्ति वा? ज्ञातव्यम् अवश्यमेतत्। अन्यत् फलं फलान्तरम्। अन्यत् इति यदा वदामः अन्तरम् इति आगच्छति। अन्यो देशः, अन्यो पक्षः, एवं देशान्तर पक्षान्तर, अन्यत् राज्यम्, अन्यः कालः, अन्यः समयः, अन्यः जनः, जनान्तरम् इति तत्सर्वं नपुंसकलिङ्गे भवति। अस्तु, गण्डान्तरम् इत्युक्ते तथा नास्ति, कन्नडभाषया यदस्ति तत् संस्कृतपदं नास्ति खलु। गण्ड इत्युक्ते पतिः इत्यस्मिन् अर्थे। अग्रे सुन्दरलेखनी इत्यत्र सुन्दरी लेखनी, सुन्दरलेखनी। उन्नतमहिला, उन्नतमहिला। एषः द्विगुः। द्विगुः सर्वदापि स्त्रीलिङ्गे एव भवति। त्रयाणां लोकानां समाहारः त्रिलोकी। षण्णां मातॄणाम् अपत्यं षण्मातुरः इति भवति। एवं पञ्चगवधनः इति भवति। एतस्य विषये अग्रिमकक्षायां चिन्तयामः। त्रिलोकी इत्यादिषु स्त्रीलिङ्गता भवति। अधिकारी इतिवत् पुल्लिङ्गशब्दः न। त्रिलोकी इति स्त्रीलिङ्गम्, अतः त्रिलोकी, त्रिलोक्यौ, त्रिलोक्यः इति रूपं भवति इति। कतिचन पदानि यथा पञ्चपुस्तकी, दशगणी, पञ्चवटी इत्यादयः अत्र आगच्छन्ति इति। पञ्चपात्रं, चतुर्युगं, त्रिभुवनम् इत्यत्र स्त्रीलिङ्गता। सप्ताह इत्यादि एतद् द्विगुसमासे बहु मास्तु। एतद् नै समासः। न सन्देहः, न विघ्नः, न सन्तोषः, न ज्ञानं, न उपलब्धिः, न आनुकूल्यम्। एतद् भवन्तः सर्वेपि जानन्ति इति कृत्वा अन् इति भवति यदि अग्रे अकारान्त किम् अजन्तः भवति। न इष्टम् अनिष्टम् इति सर्वं भवति इति अस्माभिः अवश्यं ज्ञातव्यम्। भवतु तर्हि एतस्य उदाहरणानि वयं वक्तुं शक्नुमः नै समासस्य। उत्तमम्। अग्रे उत्तमम्। प्राप्तं। न विद्या अविद्या। उत्तमम् उत्तमम्। न अति अनति। उत्तमं, तत्रैव अस्ति तत्। अस्तु, भवान् न दृष्टवान्। न उक्तम् अनुक्तम् इति। पश्यतु, स्मरणीयं व्यञ्जनशब्दानाम् आदौ अ इति योजनीयं, स्वरशब्दानाम् आदौ अन् इति योजनीयं। यत्र तिङन्तरूपं भवति तत्र नै समासः न करणीयः, भ्रान्तिः न करणीया। अकरोत् इत्यस्य अर्थः कः? कृतवान् इत्येव। सः कः लकारः? अकरोत् इति। लङ् लकारः। करोति इत्यस्य अकरोत् इति रूपं न।
परन्तु कृतम् इति अस्ति तत्तु तिङन्तं नास्ति सुबन्तम् अस्ति अतः तत्र नै समासः भवति न कृतम् अकृतम् इति भवत्येव सहजतया इति एतत् सर्वं मास्तु बहुव्रीहिं पश्यामः अन्यपदार्थप्रधानः बहुव्रीहि बहुव्रीहौ सामान्यतः यस्य सः येन सः इति उदाहरणरूपेण भवति एषः तु अस्माकं साहित्यिकानाम् अत्यन्तप्रसिद्धः समासः बहुव्रीहि समासे समासान्तप्रत्ययाः कुत्रचित् भवन्ति इति पश्यतु आरूढः रथः येन सह आरूढरथः अन्यपदार्थः कः इति अहम् आवरणे ब्रैकेट् मध्ये लिखितवान् आरूढरथः कः जनः कृतं भोजनं यया सा महिला गलितानि पुष्पाणि यस्मात् सः वृक्षः अरुणः सारथी यस्य सः पीतम् अम्बरं यस्य सः पीताम्बरः विष्णुः इति पश्यतु अत्र समानाधिकरण बहुव्रीहेः उदारं मनः यस्य सः उदारमनाः इति भवति सकारान्त शब्दानां बहुव्रीहि समासे अस्माभिः किञ्चित् जागरूकता करणीया मनः इति सकारान्त शब्दः अतः उदारमनाः इति प्रथमा विभक्ति एव दीर्घः भवति इति तर्हि प्राप्तं यशः येन सह यशस्कः इति वक्तुं शक्यते नो चेत् प्राप्तयशाः इति भवति तद् एकवचनमेव प्राप्तयशाः उन्नतं शिरः अथवा कंपितं शिरः यस्य सः कंपितशिरः न एकवचने एव दीर्घः कंपितशिराः कंपितशिरसौ कंपितशिरसः अधिकं वयः यस्य सः अधिकवयाः किञ्चित् वेगेन वदन्नस्मि अल्पजनाः सन्ति चेत् वेगेन ग्रहीतुं शक्नुवन्ति अतः अधिकजनाः सन्ति चेत् सर्वत्र इतस्ततः पश्यन्ति सः किं वदति सः अवगतवान् वा न वा इति भवतामपि भ्रान्तिः भवति अतः मन्दं पाठयामि इदानीम् अल्पाः सन्ति खलु अतः तर्हि उन्नतं शिरः यस्य सः अधिकं वयः यस्य सः प्राप्तं यशः येन सः एवं सर्वं भवति अन्यविचाराः सन्ति वस्तुतः तद् अस्माभिः ज्ञातव्यं परन्तु इदानीं समयः नास्ति अतः त्यजामि विषं कंठे यस्य सः पुत्रेण सह वर्तते इति सपुत्रः इति सः पूर्वपदः बहुव्रीहि वयं साहित्यदर्पणे अथवा काव्यप्रकाशे पठामः अदोषौ सगुणौ इति तत्र एतदेव गुणेन सह वर्तते इति सगुणौ न विद्यते पुत्रः यस्य सः अपुत्रः अदोषौ इत्यत्र न विद्यते दोषः यस्य सः अदोषः इति वयं वदामः खलु एवं गजस्य आननम् इव आननं यस्य सः गजाननः इति एतावत् बहुव्रीहिं पठित्वा यद्यपि एषः साहित्यिकानां बहु प्रसिद्धः समासः अस्माभिः ज्ञातव्यः अतः भवन्तः पञ्च वा लिखेयुः इदानीं बहु सरलम् अस्ति येन सह यस्य सः इति महोदय अत्र अधिकः वयस्कः अधिकं वयस्कः वयसा इति भवति अधिकवयाः इति भवति नो चेत् अधिकवयस्कः इति भवति तत्र वयस्कः मतलब वयस्कः भवति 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 अथवा अधिकवयाः इति भवति एवं पञ्च लिखन्तु भवन्तः इदानीम् उदाहरणार्थं रामः इति चिन्तयन्तु रामः कीदृशः उदारगुणः उदारं गुणः यस्य सः रामः एवं लेखितुं शक्नुवन्ति अर्जुनः इति चिन्तयन्तु अर्जुनः कीदृशः गाण्डीवं धरति अतः धृतगाण्डीवः अर्जुनः धृतं गाण्डीवं येन सः धृतगाण्डीवः तर्हि कृष्णः धृतचक्रः धृतं चक्रं येन सः एतादृशं कल्पयित्वा लिखतु
ओह सर्वे लिखन्तः दृश्यन्ते अद्यैव, यतोहि अन्तिमदिनं खलु। अस्तु, कोऽपि पठति वा? त्रयं चेत् पठतु। बहु उत्तमं। हा चन्द्रः शेखरे, बहु उत्तमं, बहु उत्तमम्। अन्यदस्ति वा? तत्र सुष्मितायाः पार्श्वे एका अस्ति खलु, भवती पठतु। नाम किम्? ओ, सापि श्रीलक्ष्मी। तर्हि पठनीयमेव। लक्ष्मी इति अहम् उक्तवान्, श्रीलक्ष्मी इति। भवती तर्हि उभयतः श्रीलक्ष्मीका इति भवति। उभयतः श्रीलक्ष्मीः यस्याः सा। तद् स्वीकरोतु मैक्, नो चेत् उच्चैः वदतु। तद् न वदति, अहं जानामि, अतः मैक् स्वीकरोतु। शूलं पाणौ यस्य सः शूलपाणौ। हा, उत्तमम्। एकमेव वा? बहु लिखन्ती आसीत्, एकमेव लिखितवती वा? शिवरञ्जनी वदतु। दिगम्बरं यस्य सः दिगम्बरः। हा, लम्बम् उदरं यस्य सः लम्बोदरः। हा, अल्पम् आयुः यस्य सः अल्पायुः। बहु उत्तमं। तावदेव। वदतु। शीघ्रं कोपः। उत्तमम्। एवं भवतु। अन्तिम एकं विचारम् अत्र दृष्ट्वा समापयामः। एक एव शब्दः, एकमेव पदं, परन्तु भिन्न भिन्न रूपेण समासं वक्तुं शक्नुमः। उदाहरणार्थं पीताम्बरम् इति एकं पदम् अस्ति। अहं द्रष्टुं न शक्नोमि, पठति वा मनस्विनी? पीतम् अम्बरं यस्य सः तं बहुव्रीहिः भक्तः पीताम्बरं नमति। अत्र कः अर्थः पीताम्बरम् इत्यत्र? विष्णुः इति लिखितं वा तत्र? नास्ति खलु? अस्तु, अग्रे। पीतं च अम्बरं च कर्मधारयः बालकः पीताम्बरं प्रक्षालयति। अत्र कः अर्थः पीताम्बरम् इत्युक्ते? वस्त्रं प्रक्षालयति इति अर्थः, परन्तु पदं समानं पीताम्बरम् इति। अर्थं दृष्ट्वा समासः एवं। पश्यतु, अत्र अन्यदस्ति। अपुत्रः, न विद्यते पुत्रः यस्य सः बहुव्रीहिः, यथा अपुत्रः दशरथः यागं कृतवान्। अन्यद् अपुत्रः, न पुत्रः अपुत्रः। अपुत्रः कंसः पितरं बद्धवान्। अपुत्रः किमर्थं? पुत्रयोग्यं कार्यं सः न कृतवान्, अतः अपुत्रः। इदानीं वदन्ति खलु पितरः, भवान् परीक्षायाम् अनुत्तीर्णः भवति चेत् मम पुत्रः एव न, तस्य अर्थः अपुत्रः इति। तथा कंसः किमर्थं? पितरमेव कारागारे स्थापितवान्, सः अपुत्रः न, तस्य पुत्राः आसन्, परन्तु अपुत्रः, पुत्रः सः एव पुत्रः न इति अर्थः। अत्र एकत्र बहुव्रीहिः, एकत्र नै इति अस्ति। पर्याप्तम्। अत्र समासविषये चाटुश्लोकः। एतादृशसमासः न करणीयः इति अस्ति। भाषाद्वयस्य पदमुपयुज्य एवं कुर्वन्ति। अरसकुमारः इति हालोत्पादनम्, एडहस्तः, खाररसः, देशकायकः इति सर्वं कुर्वन्ति। एतादृशं न करणीयं समासे इति अस्ति। हालोत्पादकरसङ्घः इति अस्ति खलु, तादृशं वस्तुतः न करणीयम्। अस्तु, धन्यवादः। पुनः मिलामः अग्रिमकक्षायां।
भवतु। धन्यवादाः। अधुना 15 मिनिट्स् ब्रेक् वर्तते, अतः सर्वेपि अल्पाहारं स्वीकृत्य पुनः 11:15 अत्र आगच्छन्तु।